ॐ अचिन्त्यव्यक्तरूपाय निर्गुणाय गुणात्मने समस्तजगदाधार मूर्तये ब्रह्मणे नमः। ॐ गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरु साक्षात् गुरु परब्रह्म साक्षात् ब्रह्म तस्मै तस्मै श्री गुरवे श्री नमः। गुरुवे नमः। ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ओम गुरुचरण कमलेभ्यो नमः। सर्वेभ्यो देवेभ्यो नमः। श्री राम जय राम जय जय राम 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 श्री राम जय राम जय जय राम। अयि भो मित्राणि, अस्मिन् दिने अस्माकं चर्चा स्पष्टाधिकारस्य बहु महत्वपूर्णविषयो वर्तते। ज्यामानं ज्यासाधनं तस्मिन् विषये अस्माकं चर्चा जाता। एतस्मिन् विषये तर्हि सर्वादौ ज्या का तद्विषये पश्यामः। एकवारं पश्यन्तु, एकवारम् अत्र चित्रेण उपस्थापयामि। पृष्ठे आगच्छतु। अत्र पश्यन्तु। एवम् अत्र पश्यन्तु। एकवारं कुर्मः। कथं कथं ज्ञामानं ज्ञायते तस्य कृते सर्वादौ वृत्तस्य निर्माणं क्रियते। श्रीगुरुवे नमः। दिनाङ्कः अस्ति अद्य 7 दिनाङ्कः। समयः वर्तते अस्तु। अत्र पश्यामः। अत्र एकस्मिन् वृत्ते षष्ट्याधिकत्रिशतम् अंशाः वर्तन्ते। षष्ट्याधिकत्रिशतम् अंशाः एकस्मिन् वृत्ते वर्तन्ते। षष्ट्याधिकत्रिशतम् अंशाः। यदि वृत्तस्य चत्वारः भागाः क्रियन्ते चेत् तदा प्रत्येक भागस्य कृते 90 अंशाः भवन्ति। 90 अंशाः। अत्रापि 90 अंशाः। अत्रापि 90 अंशाः। अत्रापि 90 अंशाः। प्रत्येकस्मिन् पादे 90 अंशाः भवन्ति। 90 अंशस्य चत्वारः भागाः अत्र भवन्ति। अत्र पश्यन्तु। यदि एतस्य प्रथमपादं, द्वितीयपादं, तृतीयपादं, चतुर्थपादं संज्ञा अस्माभिः दीयते। पुनः एकवारं पश्यन्तु। प्रत्येकस्मिन् वृत्ते प्रत्येकस्मिन् वृत्ते षष्ट्याधिकत्रिशतम् अंशाः भवन्ति।
षष्ट्याधिक 300 अंशाः। तर्हि एकस्मिन् वृत्ते चत्वारः पादाः भवन्ति। चत्वारः पादाः। प्रत्येकस्मिन् पादे 90 अंशाः। तर्हि अत्र स्पष्टां याति यत् प्रत्येकस्मिन् वृत्ते चत्वारः पादाः भवन्ति। प्रत्येकस्मिन् वृत्ते षष्ट्याधिक 300 अंशाः भवन्ति। प्रत्येकस्मिन् पादे 90 अंशाः भवन्ति। एतस्य एव त्रिज्या त्रिज्या एकस्मिन् पादे भवति। त्रिज्या नाम त्रयाणां राशीनां ज्या। त्रयाणां राशीनां ज्या भवति त्रिज्या। अर्थात 90 अंशानां ज्या त्रिज्या भवति। यतो हि प्रत्येकस्मिन् राशौ 30 अंशाः भवन्ति। प्रत्येकस्मिन् राशौ 30 अंशाः भवन्ति। प्रत्येकस्मिन् राशौ 30 अंशाः भवन्ति। तर्हि राशित्रयं यदि राशित्रयम् अस्ति चेत् तदा त्रयाणां राशीनां 90 अंशाः। त्रयाणां राशीनां ज्या भवति त्रिज्या। त्रिज्या एषा त्रिज्या भवति वृत्तस्य अर्धं नाम त्रिज्या। तस्य वृत्तस्य अर्धं नाम त्रिज्या। अत्र पश्यन्तु, अत्र यदि ए लिख्यते, अत्र बी लिख्यते चेत्, अत्र सी, अत्र डी, अत्र ई, अत्र त्रिभुज चत्वारः त्र्यस्र अत्र एकस्मिन् वृत्ते अत्र निर्मिताः वर्तन्ते। सर्वादौ ए बी ई, ए बी ई एषः त्र्यस्र वर्तते। एवमेव ए बी डी, एवमेव डी बी सी, एवमेव सी बी ई। तर्हि चत्वारः पादाः अत्र अस्माभिः निर्मिता क्रियन्ते। तर्हि त्रिज्या का भवति? अत्र एकवारं ध्यानेन पश्यन्तु। अत्र त्रिज्या ज्ञानाय किम् एतः आरभ्य बी पर्यन्तम् अर्धवृत्तं भवति, अर्धव्यासः भवति। अर्धव्यासस्य एव अपर्णां भवति त्रिज्या। त्रिज्या अर्धव्यासस्य अर्धं भवति। व्यास भवति एतः आरभ्य सी पर्यन्तम्। एतः आरभ्य सी पर्यन्तम्, ईतः आरभ्य डी पर्यन्तम् अपि व्यासमानं भवति। तर्हि वृत्तव्यासस्य लक्षणं भवति यदि भूकेन्द्रात् परिधिं गता रेखा, भूकेन्द्रम् अत्र वर्तते, अत्रापि परिधिः तु एषा परिधिः वर्तते। भूकेन्द्रात् परिधिं गता, परिधिः तु अत्रापि भूकेन्द्रात् परिधिं गता रेखा भवति त्रिज्या। तर्हि एषा त्रिज्या भवति अर्धव्यासस्य अपरनाम भवति त्रिज्या। तर्हि ततः द्विगुणं यदि क्रियते, यतोहि यत्र भूकर्णस्य भूव्यासस्य मानम् अस्माभिः मध्यमाधिकारे पठितं, तत्रैव एतस्मिन् विषये चर्चा जाता यत् राशि तर्हि भूकर्ण विषये योजनानि शतान्यष्टौ भूकर्णौ द्विगुणानि तु। तर्हि अष्टौ शतानि योजनानि अर्धव्यासमानम् अस्ति। ततः द्विगुणं क्रियते चेत् तदा व्यासमानम्। अत्र पश्यन्तु, व्यास भवति एतः आरभ्य सी पर्यन्तं व्यासमानम् अस्ति।
एवमेव ईतः आरभ्य डि पर्यन्तम्। तर्हि व्यासस्य सूत्रं किम्? अर्धव्यासस्य द्विगुणं, त्रिज्यायाः द्विगुणं तद् भवति। तर्हि इतोपि इतोपि भूकेन्द्रात् वृत्तस्य परिधिं गता, भूकेन्द्रात् वृत्तस्य परिधि उभयदिशि, वृत्तस्य उभयदिशि अत्रापि अस्ति अत्रापि अस्ति। व- भूकेन्द्रात् विरुद्ध उभयदिशि, विरुद्ध, विरुद्ध नाम यदि एका रेखा अत्र क्रियते अपरा रेखा ततः विरुद्धे, यदि एका रेखा पूर्वस्यां दिशि क्रियते तदा अपरा दक्षिणस्यां दिशि, एवमेव उत्तरस्यां दिशि यदि एका रेखा क्रियते तदा अपरा रेखा क्रियते उत्तरे, एवमेव। तर्हि व्यासरेखा कः भवति? अत्र व्यासरेखा कः? व्यासरेखा का व्यासरेखा एसी। भवति, व्यासरेखा भवति भूकेन्द्रात् वृत्तस्य वृत्तस्य परिधिं गता, वृत्तस्य उभयदिशि परिधिं गता, उभयदिशि नाम विरुद्ध उभयदिशि, वृत्तस्य उभय विरुद्ध दिशि गता, उभय नाम वामे अपि गच्छति दक्षिणे अपि, वा ऊर्ध्वे अपि गच्छति अधः अपि। भूकेन्द्रात् उभयदिशि वृद्ध परिधिं गता रेखा भवति व्यासरेखा, एषा व्यासरेखा अस्ति। अत्रापि परिधिं प्रति गमनमस्ति, अत्रापि ततः एषा रेखा वर्तते त्रिज्या, एतस्य विरुद्ध दिशि नाम अत्रापि अर्धव्यास क्रियते। तर्हि एतः आरभ्य सि पर्यन्तं व्यासमानं भवति अत्र। तर्हि व्यासस्य अर्धं भवति त्रिज्या, त्रिज्यायाः मानम् अत्र एतः आरभ्य बि पर्यन्तं, वा ईतः आरभ्य बि पर्यन्तं कुत्रपि वृत्ते वृत्ते कुत्रपि भूकेन्द्रात् कुत्रपि परिधिं गता रेखा अत्रापि रेखा क्रियते चेत् तदा एषापि त्रिज्या, एषापि त्रिज्या, एषापि त्रिज्या वर्तते, एषापि त्रिज्या वर्तते, एषापि त्रिज्या, यतोहि भूकेन्द्रात् परिधिं गता रेखा भवति त्रिज्या। तर्हि भूकेन्द्रात् उभयदिशि विरुद्ध दिशि गता रेखा भवति ज्या, तर्हि क्षमामि व्यासमानम्। अत्र पश्यन्तु, यदि यदि भूकेन्द्रात् यदि अत्र रेखा क्रियते, अत्र क्रियते, अस्तु पश्यन्तु एकवारम्, अत्र रेखा मया कृता भूकेन्द्रात्, तर्हि एषा भवति त्रिज्या। तर्हि त्रिज्या किमर्थं? भूकेन्द्रात् परिधिं गता रेखा, ततः विरुद्ध दिशि गम्यमाना रेखा अत्र उपस्थापिता, अत्र पश्यन्तु गम्यमाना विरुद्ध दिशि। तदा सूत्रं किम् अस्ति? सूत्रमस्ति भूकेन्द्रात् उभयदिशि, उभयदिशि अत्रापि अस्ति अत्रापि अस्ति रेखा, उभयदिशि गता, उभयदिशि विरुद्ध, उभयदिशि विरुद्ध दिशि, उभयदिशि अपि वर्तते, उभयदिशि वर्तते, विरुद्ध दिशि एतस्य विरुद्धं वर्तते, अत्र अपोजिट, विरुद्धं नाम अपोजिट। अत्रापि ए बी अत्र रेखा अस्ति, एतस्य विरुद्धम् अस्ति बी सी। अत्र अनेन किं ज्ञायते? व्यासरेखायाः मानमत्र, व्यासरेखा का एतत् सम्बन्धित ज्ञानमत्र अस्माभिः प्राप्यते। अन्यस्मिन् चित्रे इतोपि किञ्चित् उपस्थापयामि। अत्र पश्यन्तु, अत्रापि वृत्तस्य निर्माणं मया कृतं। प्रत्येकस्मिन् वृत्ते षष्ट्याधिकत्रिशतम् अंशाः,
प्रत्येकस्मिन् पादे 90 अंशाः, 90 अंशानां चत्वारः पादाः अत्र एकस्मिन् वृत्ते भवन्ति। परन्तु यदि उच्चस्थानम् अत्र अनुमीयते, उच्चं नाम अत्र, अत्र नीचस्थानम्, उच्च नीच नामक स्थानम् अत्र मया स्थापितः। अत्र किम् अस्ति, उच्चात् 90 अन्तरम्, उच्चात् 90 अन्तरं यदि भवति तदा गणना कथं कर्तव्या। यदि ग्रहस्थानम् अत्र भवति, अत्र भवति इत्युक्ते किम्, अत्र ए बी सी, अत्र पश्यन्तु, ए उ अनयोः मध्ये कुत्रचित् ग्रहस्थानमत्र मया लिखितः। तदा तस्य ज्ञानाय कथं ज्यामानं क्रियते, तस्य सूत्रम् अद्य ह्यस्मिन् दिने अपि उपस्थापितम्, अद्य अपि उपस्थापनीयं वर्तते। अतः पश्यन्तु, ऊतः ए मध्ये यदि ग्रहस्थानमस्ति चेत् तदा गणना कथं कर्तव्या। एवमेव एतः नी पर्यन्तं यदि ग्रहस्थानमस्ति तदा कथं गणना कर्तव्या। नीतः सी पर्यन्तं यदि ग्रहस्थानमस्ति तदा गणना कथं कर्तव्या। यदि सीतः ऊ पर्यन्तं यदि ग्रहस्थानमस्ति तदा गणना कथं कर्तव्या। एतस्मिन् विषये समाधानाय ज्यासाधनम् अपेक्षितम्। अत्र पश्यन्तु, ऊतः ग्रहपर्यन्तं यदन्तरमस्ति तेनैव ज्यामानं भवितुमर्हति। यदि ऊतः ग्रहस्थानमत्र अस्ति, ऊ नाम उच्च, ग्रहस्य उच्चस्थानम्, अत्र ग्रहस्थानम्, यदि अत्र ग्रहस्थानम् अनुमीयते तदा ऊतः ग्रहपर्यन्तं यावदन्तरम्, अर्थात् मध्यमग्रहात् वा स्पष्टग्रहात् यदि उच्चः विशोध्यते, अत्र स्पष्टग्रहाणां साधनं तु करणीयं, परन्तु अस्माकं पार्श्वे ये ग्रहाः सन्ति ते भवन्ति मध्यमग्रहाः। अतः मध्यमग्रहाः ये वर्तन्ते, मध्यमग्रहाः ये वर्तन्ते, तेषु मध्यमग्रहेषु तस्य उच्चं विशोध्यते। तावत् यदि अन्तरं भवति तर्हि भान्तरम्, तर्हि भा मध्ये यदि अन्तरमस्ति तदा प्रथमपादे यदि मध्यमग्रहात् उच्चविशोधनेन यदि अन्तरं भवति तर्हि राशितः अधिकं, षड्राशितः न्यूनं स्यात्, तदा द्वितीयपादे। एवमेव मध्यमग्रहात् यदि तस्य उच्चं विशोध्यते चेत्, यदि अन्तरं षड्भात अधिकं नवभातः न्यूनं स्यात्, तदा तृतीयपादे ग्रहस्य स्थितिः। यदि मध्यमग्रहात् उच्चं विशोधनेन ग्रहस्य स्थितिः नवभातः अधिकं स्यात्, तदा चतुर्थे पादे ग्रहस्य स्थानम्। अनेन किं ज्ञायते, अनेन अस्माभिः ज्ञायते, मंदोच्च द्वारा वा शीघ्रोच्च द्वारा, इतोपि मध्यम ग्रह शीघ्रोच्च द्वारा वा मध्यम ग्रह मंदोच्च द्वारा तस्य केन्द्रस्य ज्ञानं क्रियते। तेन केन्द्रेण एव तस्य ज्यामानं साध्यते। कथम् अत्र पश्यन्तु एकवारम्। ऋतस्य चत्वारः पादात्तर भवन्ति। प्रथमपादः, द्वितीयपादः, तृतीयपादः, चतुर्थपादः क्रमशः। अत्र पश्यन्तु, उच्चात् शनैः शनैः वर्धिष्णु वर्तते। अत्र प्रथमपादे शनैः शनैः वर्धिष्णु वर्तते। अग्रे गच्छति, मानमपि वर्धितं वर्तते। अत्र द्वितीयपादे तथा नास्ति। द्वितीयपादे तर्हि सर्वाधिकं वर्तते, यतोहि त्रिज्यातः एव आरभ्यते।
ततः किंचित न्यूनम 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 न्यूनम, प्रथम पादे वृद्धि, द्वितीय पादे ह्रासः, एवमेव तृतीय पादे पुनः वृद्धि, वृद्धि भवति, अत्र वृद्धि भवति। अत्र पश्यन्तु, स्पष्टतया दृश्यते। आचार्यः आचार्यः रविवामन महोदयः आम् आम् महोदय, पश्यामि स्पष्टतया पश्यामि। रिवाम हस्ते, समय ऐसा आ गया, दोनों हाथों से काम चलाना पड़ेगा, एक से काम नहीं चलेगा। अस्तु, अत्र पश्यन्तु, अत्र अन्तरं न्यूनमेव, ततः अन्तरम् अधिकमस्ति, एवमेव एवमेव। इन्क्रीसिंग ऑर्डर। तर्हि वर्धमानं वर्धमानमस्ति, एषा एषा रेखा निरन्तरवर्धमानमस्ति, एंटी क्लॉक रूपेण स्वीकृतम्। तर्हि एकवारम् अत्र पश्यन्तु माधव महोदयः, यदि कुत्रचित् प्रश्नः अस्ति चेत् तस्य समाधानम् उपस्थापयामि। यतोहि प्रश्ने टिप्पणी पुस्तिकायां संस्थाप्य अत्र यथा मया उपस्थाप्यते तत्र एकवारं गच्छन्तु, तस्य समाधानं साक्षात् एव लभ्यते। अत्र पश्यतु, उच्चस्थानम्, अत्र भवति मध्यग्रहस्थानम्। यदि मध्यग्रहस्थानम् अर्थात् मध्यमग्रहात् उच्चं विशोध्यते चेत् यदि अन्तरं भवति त्रिभातः न्यूनम्, यदि यावदेव अन्तरं भवति तावदेव भवति अन्तरं प्रथमपादे। यदि मध्यमग्रहात् मध्यमग्रहात् उच्चं विशोध्यते चेत् तदा यावदन्तरं भवति तावदेव भवति द्वितीयपादे, यतोहि त्रिभातः अधिकम् अस्ति अत्र। यदि अन्तरमस्ति षड्भातः अधिकं, नवभातः न्यूनं स्यात्, तदा तृतीयपादे ग्रहस्य स्थितिः। यदि मध्यम ग्रहात् उच्च विशोधनेन यदि ग्रहस्य स्थितिः चतुर्थे पादे अस्ति, तदा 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 किम् अस्ति, चतुर्थे पादे तस्य स्थितिः वर्तते। अयि भौमित्राणि, किम् एतस्य अभिप्रायः किम् अस्ति? अत्र प्रथमपादे वर्धिष्णु वर्तते, एषा ज्या। अत्र पश्यन्तु, अधिकम् अधिकं भवति मानम्। अत्र पश्यन्तु, सर्वाधिकं मानम् अस्ति त्रिज्यायाः मानम्। यदि या रेखा अत्र मया वामतः दक्षिणपर्यन्तं मया कृता, यदि सा रेखा चतुर्विंशति संख्या तुल्या यदि क्रियते, तदा 24तमी ज्या या वर्तते तस्य मानं भवति त्रिज्यामानम्। एतद् भवति त्रिज्यामानम्। त्रिज्या एषा, त्रिज्या AB is equal to त्रिज्या। जी, त्रिज्या आर रेडिएशन, त्रिज्या त्रिज्या नाम 90 अंशानां ज्या, 90 अंशानां ज्या त्रिज्या वा त्रयाणां राशीनां ज्या त्रिज्या। तर्हि एतस्य मानं 3438 कलामितं मानमस्ति तस्य त्रिज्यायाः कृते। अत्र पश्यन्तु, एषापि त्रिज्या, एषापि त्रिज्या, एषापि त्रिज्या, एषापि त्रिज्या, एषापि त्रिज्या। तर्हि एकस्मिन् पादे 24 स्थानानि अत्र ग्रन्थाधारीकृत्य चिह्नितानि। तर्हि तेषां ज्या का वर्तते, प्रथमज्यायाः मानं किं, द्वितीयज्यायाः मानं किं, तृतीयज्यायाः मानं किम्, एवमेव 24 ज्यापिण्डानां मानानि कानि,
तस्मिन् विषये अत्र चर्चा प्रचलति। अत्र प्रथमपादे यदि गणना अस्ति चेत्, यदि ग्रहस्थानं मध्यम ग्रहस्थानं प्रथमपादे, तदा गणनायाः क्रमः अत्र एवम् अस्ति। यावत् क्रमः वर्धिष्णुरेखा अस्ति, ज्या रेखा वर्धिष्णुः अस्ति, निरन्तरवर्धमाना वर्तते, दृश्यन्ते। परन्तु यदि द्वितीयपादे अस्ति, सर्वाधिकं मानमस्ति प्रथम प्रथम उत्क्रमज्यायाः। एतस्य कृते क्रमज्यायाः शब्दः दीयते, एतस्य कृते उत्क्रमः दीयते। उत्क्रमः नाम ह्रासः तत्र भवति। यत्र पश्यन्तु, निरन्तरह्रासः, निरन्तरह्रासः अत्र अस्माभिः दृश्यते। निरन्तरह्रासः, निरन्तरह्रासः अत्र अस्माभिः दृश्यन्ते। पश्यन्तु, निरन्तरह्रासः। अत्र पश्यन्तु, यावत् मानम् अस्ति अत्र त्रिज्यायाः, ततः न्यूनं मानम् अस्ति प्रथम उत्क्रमज्यायाः, ततः न्यूनं मानम् अस्ति द्वितीय उत्क्रमज्यायाः। एवमेव प्रथमपादे क्रमज्या, ज्या अपि वक्तुं शक्यते। अत्र द्वितीयपादे उत्क्रमज्या, उत्क्रम नाम ह्रासः तत्र भवति। एवमेव तृतीयपादे अपि वर्धिष्णुः वर्तते। अतः तृतीयपादे अपि किं भवति? कर्मज्या। चतुर्थे पादे भवति पुनः अत्र ह्रासः। तत्र किं भवति? चतुर्थे पादे पुनः उत्क्रमज्या। अत्र प्रथम द्वितीय तृतीय चतुर्थ पादानाम् उपस्थापनं किमर्थं मया कृतं? यतोहि मध्यमग्रहः यथा अस्ति, मध्यमग्रहः यथा अस्ति, मध्यमग्रहस्य आधारेणेव तस्य ज्ञानं क्रियते। यत् प्रथमपादे तस्य स्थितिः वर्तते वा, द्वितीयपादे तस्य ग्रहस्य स्थितिः वर्तते वा, तृतीयपादे तस्य स्थितिः वर्तते। यदि मध्यमग्रहस्य मध्यमग्रहात् तस्य स्वोच्चं विशोध्यते, मध्यमग्रहात् तस्य स्वोच्चं नाम स्वोच्चम् अपि राश्यंश कला विकलायामेव अस्ति। यदि विशोध्यते चेत् तस्य अन्तरस्य नाम भवति मन्दकेन्द्रम्। यदि मन्दप्रतिवित्ते ग्रहस्य स्थानमस्ति, ततः मन्दोच्चस्य विशोधनं क्रियते। मन्दोच्चस्य विशोधनं क्रियते मध्यमग्रहात्। मध्यमग्रह माइनस मन्दोच्चस्थानं, मध्यमग्रह सूर्य स्वीक्रियते चेत् तदा मन्दोच्चस्थानमपि सूर्यस्य एव। यदि मध्यमग्रह शनि स्वीक्रियते चेत् तदा तस्य एव उच्चः, शीघ्रोच्चः, मन्दोच्चः वा स्वीक्रियते। अत्र पश्यन्तु, प्रथमपादे अस्ति चेत् तदा क्रमज्या, तस्य ज्ञानं कथं भवति? मध्यमग्रहात् उच्चविशोधनेन यः राष्ट्रकला विकलात्मक मानम् आगच्छति, तेनैव तस्य ज्ञानं भवितुमर्हति। यदि तद्मानं भवति, त्रिभातः न्यूनं स्यात्। त्रिभातः न्यूनं यदि मानमस्ति, त्रिभातः न्यूनं यदि मानमस्ति चेत् तदा, त्रिभातः न्यूनं मानमस्ति चेत् तदा प्रथमपादे। यदि मध्यमग्रहात् उच्च विशोधनेन यदि मानमस्ति त्रिभातः अधिकं, षड्भातः न्यूनं स्यात्, तदा द्वितीयपादे तस्य स्थितिः वर्तते। एवमेव यदि मध्यमग्रहात् उच्चस्थानं विशोध्यते चेत् तदा तस्य राश्यंश कला विकलात्मक मानं षड्राशितः अधिकं, नवराशितः न्यूनं स्यात्, तदा तृतीयपादे तस्य ग्रहस्य स्थितिः। एवमेव चतुर्थे पादे, चतुर्थे पादे किमर्थं कथं ज्ञायते चतुर्थे पादे ग्रहस्य स्थितिः वर्तते? मध्यमग्रहात् उच्च विशोधनेन यदि
अन्तरं भवति नवभातः अधिकं, नवभातः अधिकं वदने एव तस्य ज्ञानं भवति। तत्र द्वादशराशितः न्यूनं वदनस्य अभिप्रायः एव नास्ति, यतोहि अन्योः एकमेवास्य। नवराशितः अधिकं यदि अन्तरं भवति तदा चतुर्थे पादे तस्य मध्यम ग्रहस्य स्थितिः, तेन अस्माभिः प्रक्रिया आरभ्यते। यदि प्रथमपादे ग्रहस्य स्थानमस्ति तदा रेखा वर्धिष्णु वर्तते, उत्तरोत्तर ज्यामाने वृद्धिं भवति। यदि द्वितीयपादे तस्य स्थितिः वर्तते तदा तस्य निरन्तर ह्रासः अस्माभिः दृश्यते। यदि तृतीयपादे यदि अस्ति चेत् तदा पुनः वृद्धिः भवति। एवमेव यदि चतुर्थे पादे यदि ग्रहस्य स्थानमस्ति तदा तदा ह्रासः, जामाने ह्रासः अस्माभिः गण्यते, दृश्यते अपि। अनेन एव, अनेन ज्ञानेन एव ग्रहाणां स्पष्टीकरण साधन प्रक्रियायाम् अग्रे गन्तुं शक्नुमः। यदि एतस्य सम्यक् ज्ञानम् अस्माकं पार्श्वे नास्ति तदा अग्रे अस्माकं गति नास्ति इति मया भावयामि। अत्र प्रथम द्वितीय, तर्हि साम्यं किम् अस्ति? प्रक्रियायां साम्यं वर्तते। प्रथमे प्रथमे द्वितीये प्रथमे प्रथमे तृतीये पादे समानौ भवतः। तर्हि द्वितीय चतुर्थ स्थाने समानौ भवतः। प्रथम पादे यथा प्रक्रिया द्वितीय पादे अपि तद्वत् प्रक्रिया वर्तते। तर्हि अधुना एतावत् पर्यन्तं कथम प्रथम कर्मज्ञायाः कर्मज्ञायाः ज्ञानं कुत्रपेक्षितम्, उत्कर्मज्ञायाः ज्ञानं कुत्रपेक्षितं तद् विषयम् अत्र उपस्थापितम्। प्रथम तृतीय पादे च यदि गणना क्रियते चेत् तदा कर्मज्ञायाः आधारेण भवति इति अत्र अस्माभिः आस्वादितं। द्वितीय चतुर्थ पादे यदि गणना क्रियते चेत् तदा कथं गणना क्रियते तस्य समाधानमपि अत्र अस्माभिः प्राप्तम्। तदा मानं किं तद्विषये अत्र ह्यस्तनदिने केचन श्लोकाः अस्माभिः पठिताः। तेषु श्लोकेषु ज्यामानानि तत्र उपदिष्टानि। तर्हि प्रथमपादे यदि प्रथम ज्या अस्ति चेत् तदा तस्य मानं किं, द्वितीयजायाः मानं किं, तृतीयजायाः मानं किम्, एवमेव चतुर्थजायाः मानं किम् अस्ति तद्विषये अत्र अस्माभिः ज्ञानं प्राप्तम्। अधुना पंचदश श्लोक संख्या अस्ति स्पष्टाधिकारे। पंचदश श्लोक संख्यायां यद् लिखितं तद् उपस्थापयामि। राशिलिप्ताष्टमो भागः। राशिलिप्ता क्रियते सर्वादौ। राशिलिप्ता नाम एकस्मिन् राशौ कति अंशाः? एकस्मिन् राशौ अंशाः भवन्ति 30 अंशाः। राशि कृते एस एस शब्दः दीयते। एस नाम शैन्, शैन् नाम राशि। तर्हि एकस्मिन् राशौ 30 अंशाः, प्रत्येकस्मिन् अंशे 6 कलाः, तदा अष्टादश अष्टादश कला अष्टादशकलामितानि मानम् अस्ति एकस्मिन् राशौ। लिप्तीकरणं कृतं। राशिलिप्ता राशिलिप्ता तु कृता। राशिलिप्ता का भवति? अष्टादशशतानि कलामितानि भवति लिप्तीकरणं कृतम् एकस्मिन् राशौ। 30 अंशाः, प्रत्येकस्मिन् अंशे 6 कलाः वर्तन्ते। अतः 30 संख्यायां 6 संगुण्य मानं भवति 18 कलामितानि मानं भवति एकस्मिन् राशौ लिप्तादिकं कृतं। तर्हि यदि
लिप्तादिमानं यदि प्राप्यते चेत् तदा एतस्य अष्टमो भागः क्रियते। अष्टमो भागः एतस्य अष्टमो भागः क्रियते। एतस्य अष्टमो भागः भवति 225। 225 शून्य लभ्यते। एतद् एव मानं भवति प्रथमज्यायाः मानम्। प्रथमज्यायाः मानम् इत्युक्ते प्रथमचापः यः भवति तस्य जामानं, प्रथमचापः अपि तद्वत्, जामानमपि तद्वदेव। इत्यस्मिन् विषये मुनिशाकलस्य वचनं शृणुमः। शाकलमुनि एतस्मिन् विषये उच्यन्ते। शाकलमुनिना वचनमस्ति, वृतस्य षण्णवत्यंशो भागः, वृतस्य षण्णवत्यंशो भागः दण्डवत् दृश्यते इति। यदि वृतस्य षण्णवत्यंशः भागः, अत्र पश्यन्तु, वृतस्य प्रथमपादे 24 ज्यापिण्डानि, द्वितीयपादे अपि 24 ज्यापिण्डानि उत्कर्मज्यापिण्डानि, तृतीयपादे अपि 24 ज्यापिण्डानि, चतुर्थे पादे अपि 24 ज्यापिण्डानि। प्रत्येकस्मिन् पादे 24 ज्यापिण्डाः वर्तन्ते। यदि चतुर्षु पादेषु यदि गणना कुर्मः तदा 96 वर्तते। अर्थात वृत्तस्य यदि षण्णवत्यंशः भागः क्रियते, यदि यदि वृत्तस्य माने डिवाइडेड बाय 4 डिवाइडेड बाय 96, एकस्मिन् पादे कति अंशाः वर्तन्ते? 6+300। अत्र पश्यन्तु, गणनां पश्यामः। 360 अंशात्मकं मानमस्ति एकस्मिन् वृत्ते। तर्हि कलादिमानं लिप्तादिमानं कर्तव्यं। तदा भवति कलात्मकमानं भवति। एकस्मिन् चक्रे कति कलात्मकमानम् अस्ति। एतस्मिन् यदि 96 इत्यस्य भागः दीयते चेत् तदा 225 कलामितं मानं भवति प्रथमज्यायाः। अत्र पश्यन्तु, यदि राशिलिप्ताष्टमो भागः क्रियते तदैव 25+200 प्रथमज्यायाः मानं। यदि वृत्तस्य षण्णवत्यंशो भागः क्रियते चेत् तदापि 25+200 मानं भवति प्रथमज्यायाः। तर्हि प्रथमज्यायाः मानं तु अनयोः आधारेण समानमेव। शाकलस्य वचनं किं? वचनस्य अभिप्रायः शृणुमः। शाकलस्य वचनम् अस्ति, वृत्तस्य षण्णवत्यंशो भागः दण्डवत् दृश्यते। अर्थात एतस्य ज्ञानाय ज्या का भवति। ज्या मान साधनं न जानन्ति तेषां कृते ज्या तु प्राणवत् एव। तर्हि ज्या नहीं, ये जान है, जान निकाल देगी, जान, तथा ते वदन्ति। परन्तु ये जानन्ति तेषां कृते प्राणः आयाति। अस्माकं प्राणसञ्चारः सम्यक्तया भवेत् इति धिया ज्यामानम् अत्र मया उपस्थाप्यते। ज्या नाम किम्? कश्चन वृत्तचापस्य वृत्तस्य चापः कुत्रापि स्वीकरोतु, इतः आरभ्य एतावत् पर्यन्तं मन्ये चापमानम्। इतः आरभ्य एतावत् पर्यन्तं यदि चापमानं स्वीक्रियते चेत् तदा कथं गणना कर्तव्या? एतस्य ज्यामानं कथं साध्यते? यदि एतस्य चापस्य ज्यामानं कथं साध्यते? सर्वादौ चापस्य स्थितिः द्रष्टव्या। यदि प्रथमपादे यथा अस्माभिः स्वीकृतः उच्चात् ग्रह यावत् अन्तरं
एतदस्ति चापात्मकम् अन्तरम्। चापात्मकम् अन्तरमस्ति। चापात्मक अन्तरमेव चापस्य एव ज्या अस्माभिः ज्ञायते। चापस्य ज्या कथं भवति तस्य ज्ञानम् अनेनैव अस्माभिः क्रियते। तर्हि चाप चाप तु ऊतः आरभ्य पर्यन्तम् अस्ति चापः। तर्हि एतस्य चापस्य ज्या का तद्विषये अत्र गणना करणीया। एवमेव यदि ग्रहस्थानम् अत्र भवति द्वितीये पादे, तदा कथं कथम एतावत् चाप वर्तते। कथं चाप वर्तते? ऊतः आरभ्य ग्रहपर्यन्तं या वक्राकारा रेखा वर्तते स स स स एव चापः भवति। एतस्य चापस्य ज्या कथं साधनीया तद्विषये अत्र उपस्थापनम्। तर्हि चापस्य एव ज्या सर्वादौ यदि ज्या ज्या कस्य भवति? चापस्य एव ज्या भवितुमर्हति। ज्यायाः कृते पर्यायशब्दाः भवन्ति गुण, सिञ्जनी, ऋज्जु। ऋज्जु नाम रोप इन आङ्ग्लभाषायां रस्सी। ज्या तु साइन भवति आङ्ग्लभाषायां। तर्हि गुण गुण अपि तस्य एव पर्याय, सिञ्जनी अपि। तर्हि धनुष धनुष यद् वर्तते, धनुषस्य या प्रत्यञ्चा वर्तते, या प्रत्यञ्चा धनुषस्य वर्तते सा एव भवति तस्य धनुषस्य ज्या वा चापस्य ज्या। अत्र पश्यन्तु पुनः एकवारं। धनुष या वर्तते, धनुष निर्माणाय एकस्मिन् स्थाने फ्लेक्सिबल दण्डः, फ्लेक्सिबल तत्र छड़ी स्वीक्रियते। तत्र एकस्मिन् स्थाने बन्धनं क्रियते रज्जुद्वारा। ततः किञ्चित् तिरश्चीन् कृत्वा तस्य बन्धनम् अपरस्मिन् स्थाने क्रियते। तदा यद् बन्धनं भवति तेन बन्धनेन धनुषस्य निर्माणं भवति। तद् बन्धनरूपात्मकं सूत्रमस्ति ऋज्जु। ऋज्जु अस्ति तस्य अपरनाम। गुण अपि तस्य अपरनाम अस्ति। सिञ्जिनी अपि तस्य अपरनाम अस्ति। ज्या अपि तस्य नाम अस्ति। एतस्य पर्यायत्वेन। परन्तु ज्योतिषशास्त्रे पुल्लज्जायाः ग्रहणं नास्ति। धनोः यथा पश्यन्तु एकवारम्। अत्र पश्यन्तु। अत्र एतस्य पूर्णज्यायाः ग्रहणं न अत्र क्रियते। पूर्णज्या भवति एषा। अत्र केवल अर्धज्यायाः ग्रहणम् अस्ति। एकस्मिन् पादे यावत् ज्यामानमस्ति तावत् तस्यैव ग्रहणम्। यदि चतुर्थपादे यदि गणना क्रियते चेत् तस्य एव गणना क्रियते, न तु प्रथमपादे चतुर्थपादे अनयोः मेलनेन गणना। वस्तुतः धनु आकृतिः तु अनयोः सम्मिल्य एव चापस्य भवति। तस्य एव ज्या धनुरूपेण भवितुमर्हन्ति। परन्तु ज्योतिषशास्त्रे पुनज्यायाः ग्रहणम् अस्माभिः न क्रियते मित्राणि। ज्योतिषशास्त्रे केवल अर्धज्यायाः ग्रहणमेव अत्र अस्माभिः क्रियन्ते, न तु पूर्णज्यायाः। अत्र अर्धज्या एव अत्र गणितयोग्या। यतोहि प्रथमपादे, द्वितीयपादे, तृतीयपादे, चतुर्थपादे तर्हि कथं स्थितिः भवति, तेन कथं ज्ञानम् अस्माभिः क्रियते तद्विषयकं ज्ञानम् अत्र उपस्थापितम्। अत्र इतोपि अर्धज्यायाः ग्रहणमस्ति चेत् तदा पुनः एकवारम् अपरस्मिन् चित्रे पश्यामः। अत्र मध्ये या ज्या भवति, एषा ज्या या वर्तते, एषा या वर्तते, एषा ज्या या वर्तते, सा भवति त्रिज्या। तर्हि अत्र पश्यन्तु। अत्र मया अर्धज्या क्रियते।
तर्हि ज्यायाः सूत्रं किमस्ति परिभाषा का? ज्यायाः परिभाषा अस्ति कश्चन वृत्तचापस्य कश्चन वृत्तचापस्य कश्चन वृत्तचापस्य एक प्रान्तात् अपर प्रान्तं यावत् केन्द्रगामिनी रेखायां कृतो यो लम्बः। अत्र पश्यन्तु, अश्चन अत्र कश्चन वृत्तं स्वीकृतम्। एतस्मिन् वृत्ते एतस्य प्रथमपादः अत्र अस्माभिः गृहीतः। प्रथमपादे ग्रहस्थानम् अस्ति इति अस्माभिः कल्पितः। तदा इतः आरभ्य एतावत् पर्यन्तम् अत्र चापः क्रियते। एतावत् पर्यन्तम् एतस्य चापस्य ज्या भवति अर्धज्या। एतस्य साधनं करणीयम्। तदा एतस्य कृते सर्वादौ चापः भवति। चापस्य ज्या मानं कथं, सा विधि अत्र उपस्थाप्यते। राशिलिप्ताष्टमो भागः राशे लिप्ता क्रियते। लिप्तीकरणं कृत्वा अट्वी विभज्यते, अष्टमांशः क्रियते। तदा प्रथमं ज्यार्थम् उच्यते। एतस्य मानं भवति प्रथम ज्यामानं। प्रथम ज्यामानम् अस्मिन् विषये शाकलमुनिना वचनमपि शृणुमः। शाकलमुनिना वचनं वर्तते वृत्तस्य षण्णवत्रिंशो भागः दण्डवत् इति दृश्यते। वृत्तस्य षण्णवत्रिंशो भागः। एकस्मिन् वृत्ते षष्ट्याधिकत्रिशतमंशाः, प्रत्येकस्मिन् अंशे षष्टिकलाः आहत्य षड्शत अधिक एकविंशतिसहस्रात्मकं कलात्मकं मानं भवति एकस्मिन् भचक्रे। तर्हि एतस्य यदि षण्णवत्रिंशः भागः क्रियते चेत् तदा यथा मानमस्ति तद् मानं भवति प्रथमज्यायाः। तदा दण्डवत् दृश्यते इत्यस्य अभिप्रायः किम्? वस्तुतः अयि भो मित्राणि, चापः तु चापः तु वक्राकारः दृश्यते, वक्राकारः एवं दृश्यते। परन्तु दण्डः तु सरलरेखारूपेण, दण्डः सरलरेखारूपेण। परन्तु अत्र रहस्यात्मकं प्रतिपादितम्। यदि यदि वृत्तस्य षण्णवत्रिंशः भागः वा राशेः अष्टमो भागः, एकमेव अभिप्रायम्। यतोहि एकस्मिन् वृत्ते 12 राशयः, एकराशे अष्टमांशः यदि क्रियते तदा 12 राशीनाम् अष्टमांशः भवति। प्रत्येकराशेः अष्टमांशः क्रियते चेत् तदा अष्टमांशः 12 संगुण्येन तदा एकस्मिन् राशौ अष्टभागाः, द्वितीयराशौ अपि अष्टभागाः। एवमेव क्रमेण 12 राशिषु षण्णवत्रिंशः भागाः भवन्ति। अतः अनयोः रसमे एकमेव, गणना अपि एका एव। परन्तु अत्र एकस्मिन् स्थाने भचक्रस्य आधारेण प्रथमज्यायाः मानम् उद्बोधितम्। अपरस्मिन् स्थाने एकराशेः कलात्मकमानं कृत्वा तस्य अष्टमांशः कृत्वा 25+200 प्रथमज्यायाः मानम् अत्र आनीतम्। अयि भो मित्राणि, अत्र किं कर्तव्यम्? अत्र अस्माभिः क्रियते, अत्र ज्यामानं मानानि कानि इत्यस्मिन् विषये ह्यस्तन दिने अस्माभिः श्रुतमेव। तर्हि तस्य सम्बन्धी चित्रं प्रेषयामि। तद्विषये अवबोधाय किमपि विशेषेण मा वक्तव्यं। तत्र केवल ये केऽपि शब्दाः तत्र प्रयुक्ताः तेषां कृते कः अङ्कः स्वीक्रियते तद् ह्यस्तन दिने एव अस्माभिः श्रुतम्। अत्र वृत्तस्य षण्णवत्रिंशो भागः दण्डवत् दृश्यते इत्यस्य अभिप्रायः अस्ति। यदि वृत्तस्य षण्णवत्रिंशो भागः क्रियते वा राशेः अष्टमो भागः क्रियते तदा तत्र ज्या चापयोः अभेदः। अर्थात् चापः यथा दृश्यते तथा दण्डः,
चापवत् दण्डः तत्र वक्राकारः स्थितिः तत्र न भवति। यतोहि चापस्य अत्र चापः तु वक्राकारः, परन्तु एतदपि एषापि चापः अत्र पश्यन्तु। अत्र सरलत्वेन अत्र पश्यन्तु, सरलत्वेन सरलरेखारूपेण स्थितिः भवति चापस्य। कुत्र? यदि वृत्तस्य षण्णवत्रिंशो भागः क्रियते वा वा राशेः अष्टमो भागः क्रियते, तदा चाप ज्यामानयोः अभेदः। चापमानं यथा दृश्यते यथा दण्डः, अर्थात् अनयोः चापज्यामानयोः अभेदः इत्युक्ते प्रथम चापस्य मानम् अस्ति 25+200। तर्हि मम दूरवाणी संख्या मोबाइल, तर्हि प्रथमज्यायाः मानं यद् वर्तते पश्यतु, प्रथमज्यायाः मानं यथा अस्ति एवमेव द्वितीयज्यायाः मानमपि तद्वतेव द्वितीयज्यायाः मानमपि कर्तव्यम्। अत्र पश्यन्तु, एकवारम् उपस्थापयामि ज्यामानानि कथम्। समूहे प्रेषितं वा? समूहे प्रेषितं। चाप ज्या मानयोः अन्तरं किमस्ति? अनयोः यथान्तरम् अस्ति तेन अन्तरेणैव तर्हि सम्यक् ज्ञानं भवितुम् अर्हन्ति। अत्र एकवारं पश्यामः। तर्हि चित्रं स्वीकृत्य ह्यस्तन दिने मया कदाचित् कुत्रचित् प्रेषितं। तर्हि तद् उपविश्य एव एतस्मिन्नेव कदाचित् फोटो में अत्र पश्यन्तु। अयि भौमित्राणि, प्रथम चापस्य मानम् अंशात्मकं मानम् अत्र अष्टमांशाः भवति 45 कलाधिक त्रयः अंशाः इत्युक्ते 25+200 कलात्मकं मानम् अस्ति प्रथम चापस्य। तस्य ज्या अपि तद्वतेव 25+, अत्र पश्यन्तु, अनयोः साम्यम्। अनयोः साम्यं किमर्थं? शाकलस्य मतमपि अस्ति वृत्तस्य षण्णवत्रिंशो भागः दण्डवत् दृश्यते इति। एवमेव द्वितीय
चापस्य मानम् अस्ति 50 अधिक चतुर्शतं कलात्मकं मानमस्ति द्वितीय चापस्य, परंतु तस्य ज्या 49 अधिक चतुर्शतं कला तुल्यम् अस्ति द्वितीय चापस्य मानं, ज्यायाः मानं। चापः अस्ति 50 अधिक चतुर्शतं कलात्मकं, ज्यामानमस्ति 49 अधिक चतुर्शतं कलात्मकम्। अत्र एककलायाः ह्रासः अत्र प्राप्तः। एवमेव तृतीय एवमेव तृतीय चापे अपि पश्यामः। तृतीय चापस्य मानम् अत्र अस्माभिः यद् दृष्टः, अत्र 675 इत्युक्ते 5,700,600 मानमस्ति प्रथम तृतीय चापस्य मान त्रयाणां चापानां मानं सम्मिल्य एतद् मानम् अस्ति। तर्हि एतस्य ज्या भवति 1,70,अधिक 600। 1,70,अधिक 600 भवति तस्य ज्यामानं। तृतीय चापस्य मानं भवति 5,70,अधिक 600 कलात्मकं। तस्य ज्यामानम् अत्र चतुर्कलायाः अत्र ह्रासः अस्ति। एवमेव चतुर्थ चापस्य मानं भवति 900 कलात्मकम्। अत्र तस्य ज्या भवति 90,अधिक 800 मानमस्ति, कलात्मकमानम् अस्ति चतुर्थ ज्या पिण्डस्य। एवमेव चतुर्थ पंचम एवमेव 24 ज्यापिण्डानाम् अत्र ज्ञानम् अत्र अस्माभिः क्रियते। एतस्य प्रेषणं मया समूहे प्रेषयामि, चिन्ता मास्तु। अत्र पश्यन्तु एकवारं पुनः। अत्र 24 ज्यापिण्डानां मानम् अत्र उपस्थापितानि। ह्यस्तन दिने धवल महोदयेन अपि पावर पॉइंट उपस्थापितं। तत्रापि श्लोके एव यत्र यत्र प्रथम ज्यायाः मानं द्वितीय ज्यायाः मानम् अस्ति तत्र एव ब्रैकेट मध्ये तत्र लिखितं वर्तते प्रथम ज्यायाः मानं किं, द्वितीय ज्यायाः मानं किम्। अंकानां वामतो गति इत्यनेन तत्र ज्यामानानि अत्र ज्ञातानि वर्तन्ते। अनेन प्रकारेण प्रथम ज्यायाः मानं चापतुल्य एव, परन्तु द्वितीय चापस्य मानं भवति 50,अधिक 400 कलात्मकं। तस्य ज्यामानं भवति 49,अधिक 400 कलात्मकमानं। तद् कथम् आयाति तद्विषये एकवारम् उपस्थापनीयं वर्तते। अत्र पश्यन्तु वैभवमित्राणि, अत्र एकवारं पश्यन्तु कथम् एतस्य आनयनं क्रियते। एतस्य आनयनेन एव 24 ज्यापिण्डानां मानानि कथं साधितानि, कथम् आगतानि, तस्य समाधानम् अत्र अस्माभिः प्राप्यते, अस्माभिः क्रियते। अत्र पश्यन्तु एकवारम् उपस्थापयामि। अत्र पश्यन्तु, प्रथम चापस्य मानं 225, ज्यामानं 225, 25,200 कलात्मकं मानमस्ति चापस्य ज्यापि। यतोहि दण्डवत्तस्य दर्शनमस्ति। चापः वक्राकारः न दृश्यते, चापः दण्डवत् दृश्यते, सरलरेखावत् दृश्यते।
परंतु वक्राकारा स्थिति कुत्र यदा 50 अधिक 400 चापस्य मानं भवति तदा तत्र एककलायाः ह्रासः कथम् आयाति अत्र पश्यन्तु। अत्र सूत्रे यद् उक्तं तद् भवति राशि लिप्ताष्टमो भागः प्रथमं जातमुच्यते तत्तद् विभक्त लब्धो न तत्तद् विभक्त। अत्र पश्यन्तु 225 इत्यस्मिन् एतस्य एव भागः दीयते तदा लब्धिरूपेण एक भवति। तदा एकस्य विशोधनेन द्वितीय तर्हि पञ्चविंशत्याधिक 200 एतस्य मानं तु प्राप्तम्। ततः अग्रे 25 अधिक 200 मानं चापः यः भवति तत्र एककलायाः ह्रासः कथं तर्हि अत्र 25 अधिक 200 इत्यस्य योगः क्रियते। 50 मानमस्ति द्वितीय चापस्य। अत्र ज्यामानं किम् अस्ति तस्य साइन किं वर्तते तस्य साइन वर्तते अत्र एक इत्यस्य विशोधनं 225 - 1 = 224। 24 अत्र आयाति मानं। प्रथम ज्यायाः माने एतस्य योजनेन भवति द्वितीय चापस्य मानं भवति 449। अयम् अनुपातः अग्रे अपि गच्छति। तर्हि अनुपातः अग्रे यथावत् न गच्छति ये भवन्तानि। अयं यत् किमर्थं यतोहि प्रथम ज्यायाः मानं यथा चापस्य मानं तद्वतेव ज्यायाः मानं, परन्तु द्वितीय चापस्य मानं यथा अस्ति ततः एककलायाः ह्रासः अस्माभिः दृष्टः। एवमेव तृतीय चापस्य मानमपि एकवारं कथम् आनीयते 449 इत्यस्मिन् एतस्य भागः तत्तद् विभक्त लब्धो न तदा प्रायः एक कला अधिकः अतः लब्धिरूपेण अर्धाधिकं ग्राह्यम् इत्यनेन अङ्कद्वयं। तर्हि तदा चापः किं भवति चापः पुनः 225 योजनेन तृतीय चापः यः भवति 675 कलामितं भानं अस्ति। अत्र 449 तु एतस्य मानं। तर्हि अत्र तृतीय चापस्य मानं प्राप्तं चापः तु प्राप्तः, परन्तु ज्यामानं किं अत्र 449 इत्यस्मिन् किं योजनीयं 224 यथा पूर्वे प्राप्तं -2 = 222। अत्र अनयोः योगः क्रियते अर्थात 449 + 222 अत्र यद्मानम् अस्ति 671 अर्थात तृतीय चापस्य मानं वर्तते 75 कलात्मकम्। तस्य ज्यामानं भवति 71 एवमेव चतुर्थ चापस्यापि 225 योजनेन भवति 900 कलात्मकं मानम् अस्ति चतुर्थ चापस्य, परन्तु ज्यामानं किमस्ति 671 इत्यस्मिन् 225 तत्तद् विभक्त लब्धो न दीयते। तदा प्रायः त्रयः एव। अत्र त्रय इत्यस्य विशोधनं पुनः क्रियते 222 - 3 अत्र भवति 219। 671 + 219 = 819। तर्हि चतुर्थ चापस्य मानं यद् वर्तते तस्य ज्यायाः मानमपि एवमेव प्रकारेण 24 पिण्डानां ज्यामानानि अत्र अस्माभिः साधितानि वर्तन्ते। अत्र एतस्य क्रमः
अनेनैव प्रकारेण भवति। कर्मः कर्मानुसारेण कर्मज्यायाः मानानि यत्र अस्माभिः उपस्थापितानि। तर्हि उत्कर्मज्यायाः मानं कथं ज्ञायते तद् सम्बन्धी अपि किञ्चित् चर्चा अत्रैव क्रियते। यतोहि केवल शब्दार्थ वा अङ्कग्रहणाय एव तस्य अनुपालनं करिष्यामः, परन्तु विषयदृष्ट्या सामान्यस्थितिः अत्र पश्यन्तु। तत्र ह्रासः, अत्र द्वितीयपादे अत्र अस्माभिः ह्रासः दृश्यते चापमाने ज्यामाने। प्रथम चापस्य मानं यथा तस्य ज्यामाने ह्रासः। अत्र पश्यन्तु 3 4 34 अत्र 3 4 38 एतद् मानमस्ति त्रिज्यायाः मानं। त्रिज्यायाः मानं यत्र अस्माभिः यद् लिखितः ततः न्यूनं मानमस्ति 3 4 31। तर्हि प्रथम उत्कर्मज्यायाः मानं वर्तते सप्तकलात्मकम्। एवमेव अग्रेपि भवति 3 4 38। अत्र विशोधनेन किं भवति? 22। एवमेव प्रकारेण अत्र उत्कर्मज्यायाः मानानि अपि साधितानि वर्तन्ते। अत्र यथा त्रिज्यायाः मानं तस्मिन् माने प्रथम उत्कर्मज्यायाः मानं विशोध्यते। एवमेव द्वितीय उत्कर्मज्यायाः मानस्य ज्ञानाय प्रथम सर्वादौ त्रिज्यायाः मानं लिख्यते। 38 त्रिंशत् शतम् अधिकं मानं 3438 एतावत् मानमस्ति त्रिज्यायाः मानं, कलात्मकं मानं। ततः तस्मिन् माने प्रथम उत्कर्मज्यायाः मानं विशोध्यते। एवमेव एवमेव तृतीयस्य। अनेन प्रकारेण 24 उत्कर्मज्यायाः पिण्डानां मानमपि अस्माभिः ज्ञायते, प्राप्यते च। चित्रम् उपस्थाप्य एव तस्य समाधानम् उपस्थापयामि। अत्र मुनियोरन्दरमलाः। मुनयः नाम सप्तमुनयः, सप्तमुनि वर्तन्ते। अतः अंकस्य ग्रहणम् अत्र भवति। रन्ध्रयमलाः, रन्ध्र नाम 9, यमल नाम 2। तत्र कदाचित् मया त्रुटि कृता। अत्र एकवारं पुनः तत्र गच्छन्तु, अन्यथा संस्कारः पृथक् भवति। प्रमादः भवति चेत् तदा दोषः आयाति एव। अत्र त्रिज्यायाः मानं यदस्ति ततः तृतीय उत्कर्मज्यायाः मानं विशोध्यते चेत् तदा 29 कलात्मकं मानमस्ति। 22 नास्ति, 29 मानमस्ति। अत्र पश्यन्तु, मुनियोः एतस्य सूत्रं ग्रन्थे यद् लिखितं तद् एकवारं श्रावित्वा अग्रे चलामः। प्रोञ्ज्योत्क्रमेण प्रोञ्ज्य उत्क्रमेण प्रोञ्ज्य नाम उत्क्रमेण विशोधनीयं। प्रोज्झ्य नाम विशोधनीयं। कुतः विशोधनीयं? तदा व्यासार्थात् उत्कर्मज्याद् पिण्डका। उत्कर्मज्या पिण्डका ये वर्तन्ते तेषां विशोधनम् अयि भो मित्राणि क्रियन्ते। कथं?
यथा त्रिज्यायाः मानमस्ति ततः ततः न्यूनं क्रियते त्रयोविंशति चापस्य मानं, तदा सप्तसङ्ख्या भवति। मुनियः प्रथम उत्कर्मज्याया मानं सप्त, द्वितीय उत्कर्मज्यायाः मानं रन्ध्रयमला। रन्ध्र नाम नव रन्ध्राणि वर्तन्ते शरीरे, नव छिद्राणि वर्तन्ते। ब्रह्मरन्ध्रम् अपि स्वीकुर्मः, ब्रह्मरन्ध्रम् अपि सिद्धान्तज्योतिषे स्वीकुर्मः। यतोहि तदेव तदेव ये सत्यं जानन्ति, ये ब्रह्मवेतारः वर्तन्ते, तेषां यथा शिखा वर्तन्ते ततः एव प्राणाः निर्गच्छन्ति इति उद्घोषः। कपालक्रिया अपि अस्माभिः क्रियन्ते। कपालक्रिया यदा अन्तिम संस्कारः क्रियते, तत्र तस्य तस्य उत्तरदायी नाम तस्य दायः यस्य अस्ति, तस्य ज्येष्ठपुत्रः यदि मुखाग्नि यथा ददाति, तदा तस्मिन् समये तर्हि नौकदार दण्डं स्वीकृत्य तस्य शिरसि प्रहारः क्रियते। यतोहि तस्य उद्देश्यं वर्तते यत् एतस्य प्राणः तर्हि शिखा यत्र वर्तते ततः एव निर्गच्छेत्। एतेषाम् एतेषां ब्रह्मत्वेन एतेषां निवृत्ति भवेत्, ब्रह्मत्वेन एतेषां स्थिति भवेत् इति धिया एव सः तत्र शिरसि प्रहारः करोति। यतोहि नौकदार नौकदार दण्डेन एव तस्य तत्र प्रहारः क्रियमाणमस्ति। वस्तुतः तथा तस्य आवश्यकता एव नास्ति, परन्तु कुत्रचित् केचन अनुमनन्ति यत् अनेन अपि ब्रह्मवेता एषः भवितुमर्हति वा अग्रिम जन्मनि एतस्य ब्रह्मत्वं ब्रह्मत्वं प्राप्तेः स्थितिः एतस्य भवितुमर्हति। अत्र रन्ध्रशब्दः नव, यमलशब्दः अङ्कद्वयम्, अङ्कानां वामतो गति इत्यनेन एकोनत्रिंशत्। द्वितीय उत्कर्मज्यायाः मानम् एवमेव तृतीय उत्कर्मज्यायां रस षट्काः, रस षड् षट् षट् अत्र 66 वर्तते। एवमेव मुनीश्वराः नाम मुनि सप्त, ईश्वर एकादश, एकादश अर्थात सप्तदशाधिक एकशतम। एवमेव द्वि अष्ट एका, द्वि अष्ट अष्ट एक एक, तर्हि द्वि द्वि अष्ट एक, द्वि अशीत्याधिक एकशतम। रूप षड्दशराः, रूप एक, षड षड दश अश्विनी कुमार, एकषष्ट्याधिक द्विशतम। एवमेव सागरार्थ हुताशनाः, सागर शब्देन चत्वारः अंकः। सागर शब्दः तु अस्मान् गंभीराः ये वर्तन्ते तेषां कृते सागर शब्दः प्रयुज्यते। ये गंभीरा न वर्तन्ते तेषां कृते सागर शब्दः नास्ति। अतः सागर शब्देन चत्वारः इत्यस्य ग्रहणम् अस्माभिः क्रियते। सागर नाम चत्वारः सागराः वर्तन्ते। अर्थशब्देन पंच इत्यस्य ग्रहणमस्ति, यतोहि ज्ञानेन्द्रियग्राह्या ते एव अर्थाः। हुताश नाम अग्नि, तदा 450 अधिक 300 मानमस्ति। एवमेव खर्तु वेदा, खा शून्य, ऋतु षड्, वेद चत्वारः, षष्ट्याधिक 400 मानमस्ति अग्रिम उत्कर्मज्यायाः। नवाद्रि अर्थ, नव अद्रि नाम पर्वत, सप्त अर्थ नाम पंच, एकोन अशीत्याधिक 500। एवमेव दिग नगास्त्र्यर्थ कुंजरा, दिग भवति 10, नग नाम सप्त, त्रि नगाः त्रि, अत्र कदाचित् दिग नाम दिशा, दिशा 10 भवति, 10 दिशा भवति। दिग शब्देन 10, नग नाम न गच्छति इति नगः, पर्वताः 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 वर्तन्ते सप्त।
710 दशाधिक सप्त। अत्र त्रि अर्थकुञ्जराः, त्रि अर्थकुञ्जरा अन्यस्य मानं वर्तते। त्रीणां त्रि, अर्थनाम पञ्च, कुञ्जरनाम हस्ति, गजः, इभः, नागाः हस्तीनां कृते प्रयुक्ताः। तदा तद्मानं भवति अर्थनाम पञ्च, त्रीणां त्रयः, अर्थनाम पञ्च, कुञ्जरनाम अष्ट, तदा 350 अधिक 800। एवमेव एवमेव नग, नग नाम सप्त, अंबर नाम आकाशः शून्य, वियत नाम आकाश शून्य, चंद्र नाम एकः। सप्त अधिक 1 सहस्र कलामितं मानमस्ति, 12 उत्कर्मज्यायाः मानम्। एवमेव एवमेव मानमस्ति रूप भूधर शंकराः। रूप रूप अस्ति, रूप एक, भूधर नाम पर्वताः सप्त, शंकर एकादश, 1 सप्तति अधिक एकादश शतम मानम अस्ति, 13 उत्कर्मज्यायाः मानम्। एवमेव एवमेव अस्ति अग्रे शर, शर नाम पञ्चशराः, अर्णव नाम चत्वारः, चत्वारः अर्णवाः वर्तन्ते। अर्णव हुताश, हुताश नाम अग्नि, तिस्रा अग्नयः, एक शब्द एकः। पंचचत्वारिंशत्याधिक त्रयोदश, त्रयोदश शत, शतमितं कलात्मकं मानमस्ति, चतुर्दश ज्यापिण्डस्य। एवमेव अग्रिम अग्रिम मानमस्ति गज, गज एकांक निशाकराः। गज शब्देन अष्ट इत्यस्य ग्रहणम्, एक शब्देन एकस्य ग्रहणम् अस्ति। गज एक अंक, अंक शब्देन नव इत्यस्य ग्रहणम्। कुत्रचित् अवशिष्टः अस्ति रूप, रूप भूधर शंकरा, रूप भूधर शंकराः। तत्पश्चात् शर, अर्णव, हुताशैकाः। अग्रे भुजंग, भुजंग अक्षी शरेन्दवः। भुजंग अष्टभुजंगाः सर्पाणां जाति वर्तते, चत्वारः। अतः भुजंग शब्देन अष्ट इत्यस्य ग्रहणमस्ति। अक्षी नाम नेत्रद्वयम्, शर नाम पञ्च, इंदु नाम चंद्रः एकः। 28 पंचदश शतं संख्या तुल्यं कलात्मक मानं भवति, 15 उत्कर्मज्यायाः मानं, 15तमी उत्कर्मज्यायाः मानम्। एवमेव नव, नव रूप एकः, महिध्र, महिं धरति स महिध्रः, तर्हि पर्वताः सप्तेव, एक एक, तदा आहत्य संख्या भवति 19 संख्या तुल्यमानं भवति, 16तमी उत्कर्मज्यायाः। एवमेव एवमेव गज, गज नाम अष्टौ गजाः, अष्टौ गजाः। अंक एक, एक संख्या, अंक नव, निशाकर चंद्रः एकः। 18 अधिक 19 कलामितं मानमस्ति, सप्त, सप्त, सप्तदशतमी चापस्य। एवमेव अग्रे अग्रे अपि मानमस्ति। गुण, गुण नाम 3 गुणाः, 17 गुणाः। अश्वी, अश्वी नाम अश्विनी, अश्विनौ द्वौ स्तः। रूप एकः, नेत्र, नेत्रद्वयम्, अर्थात् त्रयोविंशत्याधिक एकविंशतिशतं कलामितं मानं भवति, 18तमी चापस्य मानम्। एवमेव पावक, पावकाग्नि गुणाश्विनः। पावक नाम अग्नि, अग्नि, अग्नि शुद्धं करोति। यत्किमपि अपवित्रमस्ति तस्य पवित्रीकरणाय अग्नौ तस्य आधानं क्रियते। यथा गुरूणां पार्श्वे छात्रः यदा गच्छति स्मः, तदा छात्रः, छात्रं प्रति गुरवः वदन्ति, तर्हि स्वस्य
भवान् समिधां स्वीकृत्य आगच्छतु। तर्हि समिधां स्वस्य दोषान् स्थापयतु, सर्वान् दोषान् परिमार्जयतु इति धिया संकल्पित्वा तत्र अग्नौ एतेषां समिधानाम् आधानं करोतु। तेन एव पवित्रीकरणं भवति। अतः पावक नाम अग्नि, अग्नि पवित्रा, पवित्रा अग्नि, तिस्रा अग्नि वर्तते। अग्नि शब्दः अपि अत्र प्रयुक्तः। अग्नि शब्देन तु त्रयः एव, गुण, गुण नाम सत्वरजतं त्रयः एव। अश्वी, अश्वी नाम अश्विनी कुमार द्वौ स्तः। त्रयोविंशतिशतमितं कालात्मकं मानम् अस्ति। एकोनविंशतितमी चापस्य। एवमेव वसुवर्ण, वार्थ, यमलाः, वसु अष्टवसवः, अर्णव महासागरः चत्वारः, अर्थः, अर्थः नाम पंच अर्थाः, यमल, यमल नाम द्वौ स्तः। अर्थात आहत्य संख्या भवति अष्टचत्वारिंशत्याधिक पञ्चविंशतिशतं कलामितं मानं। पञ्चविंशतिशतं कलामितं मानम् अस्ति विंशतितमी चापस्य। एवमेव एवमेव अग्रे अपि मानं वक्ष्यते। पशु, पशु, पशुवर्वार्थ अग्रे तुरंग, तुरंग नाम अश्वः, सप्तेव अश्वः। ऋतुः, ऋतु नाम षड् ऋतवः। नग, नग शब्देन सप्त इत्यस्य ग्रहणम्। अश्विन, अश्विनी कुमार द्वौ स्तः। आहत्य संख्या भवति सप्तषष्ट्याधिक, सप्तषष्ट्याधिक, सप्तषष्ट्याधिक सप्तविंशतिशतं कलामितं मानम्। एवमेव, एवमेव नव अष्ट नव नेत्राणि, नव, नव, अष्ट अष्ट, नव पुनः नव, नेत्राणि नेत्रे द्वे स्तः। अर्थात आहत्य संख्या भवति एकोन, एकोननवत्याधिक एकोनत्रिंशत् शतकलामितं मानं वर्तते द्वाविंशतितमे चापस्य उत्क्रमज्यायाः मानम्। त्रयोविंशतितमे ज्यायाः मानं किमस्ति तद् वर्तते पावकैकयमाग्नः। पावक अग्नि, अग्नि पुनः तिस्रा अग्निः, एक एक। तर्हि यम, यम नाम द्वि, अग्नि नाम तिस्रा अग्न्यः। अत्र इत्यनेन त्रयोदश अधिक द्वात्रिंशत् शतं कलामितं मानमस्ति त्रयोविंशति ज्यायाः मानम्। एवमेव चतुर्विंशति ज्यायाः मानमपि अत्र उपस्थाप्यते। गज, अष्टौ गजाः, अग्नि तिस्रा अग्न्यः, सागर, सागर चत्वारः, गुणाः तिस्रा गुणाः, त्रयः गुणाः। अत्र चतुर्विंशति ज्यायाः उत्क्रमज्यायाः मानं वर्तते यथा, यथा त्रिज्यायाः मानं तद्वदेव अष्टत्रिंशताधिक चतुर, चतुरत्रिशतं, चतुर 3438। अष्टत्रिंशताधिक चतुरत्रिंशत् शतं कलामितं मानं वर्तते चतुर्विंशति ज्यायाः मानम्। एवमेव प्रकारेण उत्कर्मज्यामानानि अपि अस्माभिः, उत्कर्मज्यार्थपिण्डानां मानानि अपि अस्माभिः ज्ञातव्यानि वर्तन्ते। एतेषां ज्ञानं किमर्थम् आवश्यकं वर्तते? एतेषां ज्ञानम् आवश्यकं वर्तते यतोहि एतेषां ज्ञानं नास्ति चेत् तदा, तदा कथं, कथम् अग्रे गन्तुं शक्नुमः। अतः एतेषां ज्ञानं महत् आवश्यकं वर्तते इति धिया
क्रियांश पुरुषेण अत्र प्रसङ्गेऽस्मिन् एतस्य विषयस्य उपस्थापनं कृतम् एतावत्पर्यन्तमेव अत्रैव विरम्यते। ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तमस्तु मा विद्विषावहै। ॐ पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ॐ शान्तिः शान्तिः शान्तिः। Shanti.